श्री गायत्री स्तोत्रं 1। नमस्ते देवी गायत्री सावित्री त्रिपदेक्षरी अजरे अमरे माता त्राहि मां भवसागरात्। नमस्ते सूर्यसङ्काशे सूर्यसावित्री कोमले ब्रह्मविद्ये महाविद्ये वेदमातर्नमोऽस्तु ते। अनन्तकोटिब्रह्माण्डव्यापिनी ब्रह्मचारिणी नित्यानन्दे महामाये परेशानी नमोऽस्तु ते। त्वं ब्रह्मा त्वं हरिः साक्षात् रुद्रस्वमिन्द्रदेवता मित्रस्त्वं वरुणास्त्वं च त्वम् अग्निरश्विनौ भगः पूषार्यमा मरुत्वांश्च ऋषयोऽपि मुनीश्वराः पितरो नागयक्षांश्च गन्धर्वा अप्सरसां गणाः रक्षो भूतपिशाचाश्च त्वमेव परमेश्वरी ऋग्यजुस्सामविद्याश्च अथर्वाङ्गिरसानि च त्वमेव सर्वशास्त्राणि त्वमेव सर्वसंहिता पुराणानि च तन्त्राणि महागममतानि च त्वमेव पञ्चभूतानि तत्त्वानि जगदीश्वरी ब्राह्मी सरस्वती सन्ध्या तुरीया त्वं महेश्वरी तत्सद्ब्रह्मस्वरूपा त्वं किञ्चित् सदात्मिका परात्परेशी गायत्री नमस्ते मातरम्बिके। चन्द्रकलात्मिके नित्ये कालरत्रि स्वदे स्वरे स्वहाकारे ग्रीवक्त्रे त्वां नमामि जगदीश्वरी। नमो नमस्ते गायत्री सावित्री त्वं नमाम्यहं सरस्वती नमस्तुभ्यं तुरीये ब्रह्मरूपिणी। अपराधसहस्राणि त्वसत्कर्मशतानि च मत्तो जातानि देवेशी त्वं क्षमस्व दिने दिने। इति श्रीमद् वसिष्ठसंहितायां श्रीगायत्री स्तोत्रम्।